गुरुभ्यो नमः। महाभाष्यं पस्पशाह्निकं तत्र इतः पूर्वम् आनुषङ्गिकप्रयोजनानां मध्ये त्रीणि प्रयोजनानि पठितानि। ते सुराः दुष्टशब्दः यदधीतम् इति। तदनन्तरं चतुर्थं प्रयोजनं यस्तु प्रयुङ्क्ते कुशलो विशेषे शब्दान् यथावद् व्यवहारकाले सोनन्तमाप्नोति जयं परत्र वाग्योगवित् दुष्यति चापशब्दैः इति विद्यते। इदानीं तावत् इतः पूर्वतन वाक्ये दुष्टशब्दः स्वरतो वर्णतो वा मिथ्या प्रयुक्तः न तमर्थमाः इत्यत्र मया यः अर्थः अभिप्रेतः तस्य अर्थस्य प्रतिपादकः यः शब्दः सः तथा न प्रयुक्तः अन्यथा प्रयुक्तः तर्हि सः दुष्टः इत्युक्तं। तथा नास्ति। यस्मिन् अर्थे यः शब्दः यथा प्रयोक्तव्यः तथैव सः शब्दः यदि प्रयुज्यते तर्हि किं भवति इति पृष्टे वदति तदानीं तव जयः भवति इति वदति। यस्तु प्रयुङ्क्ते कुशलो विशेषे, विशेषे इत्युक्ते अर्थविशेषे, अर्थविशेषः। इदानीं तावत् गोत्व तत्र अश्वत्वविशिष्टपदार्थं बोधयितुम् अश्वः इति तालव्यषकारः प्रयोक्तव्यः। यद् विशेषे अर्थे यः प्रयुङ्क्ते इत्युक्ते कुशलः, कुशलः सन् प्रयुङ्क्ते इत्युक्ते तालव्यषकारविशिष्टम् अश्व इति शब्दं प्रयुङ्क्ते, न तु अश्वः इति न प्रयुङ्क्ते। यस्तु विशेषे, यस्तु कुशलः विशेषे शब्दान् यथावत् प्रयुङ्क्ते विशेषे व्यवहारकाले, विशेषव्यवहारकालः नाम तत्तत् पदार्थ अभिप्रायेण यदि तत्तत् पदार्थः तत्र निर्देश्यः तदानीं तस्मिन् सन्दर्भे यः शब्दः अपेक्षितः तमेव शब्दं प्रयुङ्क्ते इत्यर्थः। यस्तु कुशलः विशेषे व्यवहारकाले शब्दान् यथावत् प्रयुङ्क्ते तस्य किं भवति? सोनन्तमाप्नोति जयं परत्र, सः परत्र अनन्तं जयं प्राप्नोति इत्युक्ते अन्यस्मिन् लोके तस्य जयः भवेत् इति एतावत्पर्यन्तम् एकः विषयः। स एव वाग्योगवित्, वाग्योगवित् तत्र वाचः, वाचकस्य शब्दस्य केन, कस्य शब्दस्य केन अर्थेन सह सम्बन्धः इति एतत् सर्वं जानाति। अश्वः इति तालव्यः, तालव्यविशिष्टशब्दस्य केन अर्थेन साकं योगः सम्बन्धः। अश्वः इति दन्त्यसकारविशिष्टस्य शब्दस्य केन अर्थेन सह योगः इति योगं जानाति। सः वाग्योगवित् दुष्यति च अपशब्दैः, अपशब्दैः दुष्यति। साधुशब्देन जयः भवेत्, अपशब्देन किं भवति? दोषः अपि तस्य भवति, दोषयुक्तः भवति इति विद्यते। इदानीं संशयः, कः अपशब्दैः दुष्यति? वाग्योगवित् तावत् यः वाग्योगवित्, यः कुशलः सः अनन्तं जयं प्राप्नोति इति उक्तम्। अपशब्दैः अपशब्दैः दुष्यति इति उक्तम्। अपशब्दैः कः दुष्यति? कः? वाग्योगविदेव इति भाष्यकारः वदति। यः वाग्योगवित् तस्य जयः अपि भवति, दोषः अपि भवति, दुष्यति अपि सः। वाग्योगविदेव कुत एतत्, कथम् एतद् भवति? यः वाग्योगवित् साधुशब्दज्ञानी तस्य किं भवति? जयः भवति। तत्र अपशब्दैः दोषः भवति इत्युक्ते अपशब्दप्रयोगं सः न कृतवान् किल। अपशब्दैः दुष्यते इत्युक्ते अपशब्दप्रयोगमेव सः न कृतवान्, तर्हि कथं वा पराजयः भवेत्, दोषः भवेत् इति पृच्छति। कुतः एतत्? तदानीं भाष्यकारः वदति सत्यं, सः कुशलः अपशब्दं न प्रयुक्तवान्, परन्तु अपशब्दान् सः जानाति किल इति वदति। कथं? सः साधुशब्दं प्रयुक्तवान्, यदि साधुशब्दं प्रयुक्तवान् तर्हि साधुशब्दज्ञानं तस्य विद्यते इति ऊहितुं शक्नुमः। असाधुशब्दज्ञानमपि तस्य विद्यते इति कथम्? असाधुशब्देन तस्य पराजयः, दोषः भवेत् इति कथम् उच्यते? यो हि शब्दान् जानाति अपशब्दान् अपि असौ जानाति इति वदति। यदा एते शब्दाः
साधुशब्दाः इति यस्य ज्ञानं विद्यते तस्य एते शब्दाः अपशब्दाः इत्यपि ज्ञानं भवेत् किल। तर्हि साधुशब्दज्ञानेन यदि जयः भवेत् तर्हि असाधुशब्दज्ञानेन दोषः भवति इत्यपि अङ्गीकर्तव्यं किल। यो हि शब्दान् जानाति अपशब्दानप्यसौ जानाति यथैव हि शब्दज्ञाने धर्मः, तर्हि शब्दज्ञानेन यदि जयः भवेत् एवम् अपशब्दज्ञानेऽप्यधर्मः, अपशब्दज्ञानेन अधर्मोऽपि भवेदेव। अतः यः वाग्योगवित् यः व्याकरणवेत्ता विद्यते तस्य जयः अपि भवति दोषः अपि भवति इति एतत् वाक्यं प्रतिपादयति। तदनन्तरं वदति न अन्यदपि किञ्चित् ज्ञेयम् अथवा भूयान् अधर्मः प्राप्नोति इति। यः वाग्योगवित् कुशलः विद्यते व्यवहारकाले व्याकरणवेत्ता तस्य जयः किञ्चिदिव भवेत्, दोषाः अनन्ताः भवेयुः। किं भोः किमर्थमेवम् उच्यते? अथवा भूयान् अधर्मः प्राप्नोति, किं कारणं? भूयांसः अपशब्दाः। पश्यतु, तद्यथा गौः इत्यस्य गावी गोणी गोता गोपोतलिका इत्येवमादयः अपशब्दाः। इदानीं गोत्वविशिष्ट व्यक्तिं बोधयितुं गौः इति अयमेव साधुशब्दः इति अयं जानाति। कः? कुशलः वाग्योगवित् वैयाकरणः जानाति। ज्ञात्वा किं करोति? गौः इति प्रयुङ्क्ते। एवञ्च यस्तु प्रयोगे यस्तु प्रयुङ्क्ते कुशलो विशेषे शब्दान् यथावद् व्यवहारकाले सोनन्तमाप्नोति जयं परत्र इति अस्य जयः भवेत्। किं कारणं? गौः साधुः इति ज्ञातं, गौः इति शब्दः साधुः इति प्रयुक्तवान् अपि। इदानीं त्वया किम् उक्तं? परन्तु अपशब्दप्रयोगं न कृतवान्। ज्ञाने साधुशब्दः अस्ति, ज्ञाने असाधुशब्दाः अपि सन्ति, परन्तु तस्य ज्ञाने एकः एव साधुशब्दः विषयः गौः इति। असाधुशब्दाः बहवः सन्ति। गौः इत्यस्य गावी गौणी गोता गोपोतलिका। तर्हि अयं जानाति, किं जानाति? एकस्य गौः इति शब्दस्य गावी गौणी गोता गोपोतलिका इत्येवं बहवः अपशब्दाः सन्ति इति। तर्हि साधुशब्दविषयकम् एकं ज्ञानम्, असाधुशब्द अनेक असाधुशब्दविषयकम् अनेकज्ञानं विद्यते इति कारणात् तत्र दोषाः बहवः भूयांसः दोषाः भवेयुः इति वदति। एकैकस्य शब्दस्य बहवः अपभ्रंशाः। तद्यथा गौः इत्यस्य गावी गोणी गोता गोपोतलिका इत्येवमादयः। एवञ्च किं जातं? यः अध्येति व्याकरणम् अधीतवान्, साधुशब्दं ज्ञातवान्, साधुशब्दं प्रयुक्तवान्, तस्य जयः भवति। परन्तु अनेक असाधुशब्दज्ञानमपि तस्य विद्यते इति कारणात् तत्र बहवः दोषाः भवेयुः इति एतावत्पर्यन्तम् उक्तं। तदानीं वदति विषमः उपन्यासः इत्युक्ते अस्य वाक्यस्य यत् विवरणं, यः उपन्यासः, यत् व्याख्यानं, तत् किं समं नास्ति, विषमम् अस्ति। सः विषमः अस्ति, सः उपन्यासः। न अत्यन्ताय अज्ञानं शरणं भवितुमर्हति। यो हि अजानन् वै ब्राह्मणं हन्यातु सुरां वा पिबेत् मन्ये सोऽपि पतितः स्यात् इति। मध्ये किञ्चित् उक्तं। इतः पूर्वतनवाक्यं किमस्ति इत्युक्ते, तर्हि यः व्याकरणम् अधीतवान् तस्य बहवः दोषाः इति। तदनन्तरं चिन्त्यते अथवा अवाग्योगवित् इति उक्तम्। अथ यः अवाग्योगवित् तद्विषये किम् इति प्रश्नः इत्युक्ते, यः बहुश्रमं कृत्वा व्याकरणम् अधीतवान्, वाग्योगविद् विद्यते, कुशलः विद्यते, व्यवहारकाले साधुशब्दं प्रयुक्तवान्, तस्य बहवः दोषाः, एकः एव गुणः इति त्वया उक्तं। तर्हि यः अवाग्योगवित् नाम सः व्याकरणं न जानाति। वाग्व्यवहारम् इत्युक्ते अन्यस्मिन् अर्थे अन्यं शब्दम् अयं प्रयुङ्क्ते, तस्य विषये का कथा? तस्य जयः भवति वा, दोषाः भवन्ति वा इति पृच्छति। अथ यः अवाग्योगवित्, तदानीम् उत्तरम् अज्ञानं तस्य शरणं। तस्य तावत् अज्ञानं विद्यते। अज्ञानं नाम अयं शब्दः असाधुः इत्यपि ज्ञानं नास्ति। असाधुशब्दं जानाति, असाधुशब्दम् असाधुशब्दत्वेन न जानाति।
असाधुशब्दं प्रयुङ्क्ते असाधुशब्दम् असाधुशब्दत्वेन न प्रयुङ्क्ते असाधुशब्दः इति ज्ञात्वा न प्रयुङ्क्ते सः अतः अज्ञानात् हेतुना असाधुशब्दं प्रयुङ्क्ते इति कारणात् अज्ञानं तस्य रक्षकं भवति एवञ्च तस्य पापं न भवति पुण्यं न भवति पापमपि न भवति तस्य अवाग्योगविदः अवाग्योगविदः अज्ञानं तस्य शरणं तर्हि इदानीं किं जातं कोऽपि व्याकरणाध्ययनं न कुर्यात् किं कारणं बहवः पापाः बहूनि पापानि भवेयुः इति अतः वदति विषमः उपन्यासः अयम् उपन्यासः साधुः नास्ति नात्यन्ताय अज्ञानं शरणं भवितुमर्हति अज्ञानं रक्षकं भवति अज्ञानं रक्षयति कदा इत्युक्ते यदा अज्ञानं किञ्चिदिव विद्यते तर्हि तद् रक्षकं भवति तत्र बहु जानामि परन्तु किञ्चित् एतत् न जानामि इत्युक्ते किञ्चित् विषयकम् अज्ञानं तत्तावत् किं भवति रक्षकं भवितुमर्हति अत्यन्तम् अज्ञानम् इत्युक्ते यद्यत् वस्तुतः ज्ञेयं तत्सर्वं न ज्ञातवान् अतीव अज्ञानं विद्यते तर्हि तत् रक्षकं न भवति इति वदति विषमः उपन्यासः अत्यन्ताय अज्ञानं शरणं न भवितुमर्हति अज्ञानम् अत्यन्ताय यः तावत् अत्यन्तं पापं करोति तस्य विषये अज्ञानं रक्षकं न भवति तद्वदति किं कारणम् इत्युक्ते केचन विषयाः तावत् तत्र महत्त्वपूर्णाः इति उच्यन्ते तद्विषये यदि दोषः क्रियते तर्हि दोषः एव यो हि अजानन् वै ब्राह्मणं हन्यात् सुरां वा पिबेत् मन्ये सोऽपि पतितः स्यात् इदानीं पञ्चमहापातकेषु ब्रह्मः इति ब्राह्मणहननं पञ्चमहापातकेषु अन्यतमं सुरापानमपि अन्यतमम् अयं तावत् ब्राह्मणं हतवान् परन्तु अजानन् अयं ब्राह्मणः इति अज्ञात्वा हननं कृतवान् अथवा ब्रह्महननं महापातकम् इति अज्ञात्वा किं कृतवान् हननं कृतवान् एवञ्च अज्ञानं विद्यते इति कारणात् तादृश महापातकदोषः तस्य न भवति वा इति पृष्टे भवति इति उक्तवान् अत्यन्ताय अज्ञानं शरणं न भवति यत् अत्यन्तं पापं विद्यते अत्यन्तं पापम् इति उद्घोषितं महत्पापम् इति उद्घोषितं विद्यते तस्य विषये अज्ञानं रक्षकं न भवति यो हि अजानन् वै ब्राह्मणं हन्यात् सुरां वा पिबेत् मन्ये सोऽपि पतितः स्यात् तर्हि अत्र शब्द अस्माभिः किम् उक्तं शब्दाः ज्ञेयाः ब्राह्मणेन इत्युक्तं किल तर्हि साधुशब्दज्ञानं नास्ति अस्य केवलम् असाधुशब्दज्ञानमस्ति इत्युक्ते तस्य अज्ञानमेव शरणम् इति तत् असाधु तर्हि एवं तर्हि सोनन्तमाप्नोति जयं परत्र वाग्योगविद् दुष्यति चापशब्दैः इदानीं किं जातं तस्मिन् मन्त्रे वाग्योगविद् दुष्यति चापशब्दैः इति विद्यते सोनन्तमाप्नोति जयं परत्र वाग्योगविद् इत्युक्ते अनन्तं जयं वाग्योगविद् प्राप्नोति दुष्यति च अपशब्दैः इत्यत्र कः दुष्यति इत्युक्ते वाग्योगविद् दुष्यति इति यदि वदामः तदानीमपि साधु नास्ति अवाग्योगविद् दुष्यति इत्युक्ते तदानीमपि साधु नास्ति उभयोः विपक्षयोः दोषः विद्यते तर्हि किं कर्तव्यं वाग्योगविद् दुष्यति च अपशब्दैः कः अवाग्योगविदेव यः अवाग्योगविदेव यः अवाग्योगवित् तस्य किमुक्तम् अत्यन्ताय अज्ञानं शरणं न भवति इति उक्तम् एवञ्च इदानीं साधुशब्दज्ञानं तावत् अवश्यं सम्पादनीयं तत् यदि न क्रियते तर्हि महत्पापं तद्विषये यदि अज्ञानम् इत्युक्ते अयम् असाधुशब्दः इति ज्ञानं विना यदि प्रयुङ्क्ते तर्हि तस्य दोषः भवेदेव तर्हि कः अवाग्योगविदेव वाग्योगविद् दुष्यति चापशब्दैः इत्यत्र वाग्योगवित्पर्यन्तम् एकः विषयः दुष्यति चापशब्दैः इत्यत्र अवाग्योगविति इति अस्माभिः स्वीकर्तव्यं भवतु इतः पूर्वं तया किमुक्तं यः वाग्योगवित् तस्य यथा एकैकस्यापि शब्दस्य बहवः अपशब्दाः सन्ति इति कारणात् तत्र बहु अपशब्दविषयकं ज्ञानं तस्य भवेत् इति कारणात् बहवः दोषाः भवेयुः इति त्वया उक्तं किल तद्विषये किं समाधानम् इति पृच्छति अथ यः वाग्योगवित् विज्ञानं तस्य शरणं तस्य तावत् ज्ञानं यद्यपि अनेक अपशब्दविषयकम् अनेकज्ञानं विद्यते तथापि एकसाधुशब्दविषयकम् एकं ज्ञानं विद्यते किल तदेव महत्त्वपूर्णं विद्यते इति कारणात्
तेन साधुशब्दज्ञानेन इतर असाधुशब्दज्ञानप्रयुक्तदोषाः दूरं गच्छेयुः विज्ञानं तस्य शरणम् इति उक्तं। तदनन्तरं भवतु अयं कुत्र पठितः श्लोकः क्व पुनः इदं पठितम् इति पृच्छति। भ्राजाः नाम श्लोकाः। एते श्लोकाः वस्तुतः वेदाः न सन्ति अपि तु श्लोकाः, परन्तु वेदमन्त्र निकर योग्यता विद्यते। एते के इति पृष्टे भ्राजाः नाम श्लोकाः। एतेषां भ्राजश्लोकाः इति नाम इति वदति। भ्राजश्लोकाः इत्युक्ते कात्यायनप्रणीताः श्लोकाः। कात्यायनेन भगवता एते श्लोकाः प्रणीताः, एतेषां भ्राजाः इति नाम। बहवः श्लोकाः, तेषु अयम् अन्यः श्लोकः। पृच्छति किं च भोः श्लोकाः अपि प्रमाणं तं वेदमन्त्रान् आदाय तत्र वेदमन्त्राणां प्रामाण्यम् अस्ति इति कृत्वा तदुपरि यदि विचारः क्रियते तर्हि साधु। श्लोकाः कथं वा प्रमाणानि भवितुमर्हन्ति इति पृच्छति। किञ्च भोः श्लोकाः अपि प्रमाणं किञ्चातः किं श्लोकाः प्रमाणं न भवितुमर्हन्ति वा भवन्तु नाम किञ्चातः। यदि प्रमाणम् अयमपि प्रमाणं भवितुमर्हति। यदि श्लोकः प्रमाणत्वेन स्वीक्रियते, मम निकटे कश्चन श्लोकः, सोऽपि श्लोकः कात्यायनप्रणीतः एव, एवं च सोऽपि श्लोकः प्रमाणं भवतु नाम इति पृच्छति। तत् श्लोकं वदति यदुदुम्बरवर्णानां घटीनां मण्डलं महत् पीतं न गमयेत् स्वर्गं किं तत् क्रतुगतं नयेत्। अस्मिन् श्लोके एवं प्रश्नः भवति। तत्र सुरापानं कुर्वन्ति। सुरापानार्थम् एकस्मिन् घटे तत्र स्वल्प घटाः भवेयुः, तेषां घटी इति नाम। एवं च एकैकस्मिन् घट्यां सुरादिकं निक्षिप्य भूमौ तत्र निखनन्ति। तेन किं भवति, किञ्चित् कालानन्तरं तस्य वर्णः तावत् उदुम्बरवर्णः भवति। उदुम्बरसदृशवर्णः तत्र उत्पद्यते। एवं च तादृशघटान् भूमौ निक्षिप्य तदनन्तरं तावत् एते तस्मात् यदि सुरां पिबेयुः तदानीं स्वर्गः न भवति अपि तु नरकं भवति इति वयं वदामः। परन्तु यागे तत्र घटीः निक्षिप्य तत्र सुरासदृशं किञ्चित् निक्षिप्य तत् पिबन्ति, तेन स्वर्गः भवति इति वयं वदामः। अतीव स्वल्पमेव ते पिबन्ति यागे, किञ्चित् स्वल्पं पिबन्ति तेन स्वर्गः भवति। परन्तु महत् पिबन्ति इत्युक्ते घटीनां मण्डलं महत्, तत्र अनेकाः घट्यः इत्युक्ते अनेकघटाः सन्ति। तत्र तत्सर्वं बहु घटाः सन्ति, घट्यः सन्ति, तत्सर्वम् अयं पीतवान्, तत्र विद्यमानसुराः पीतवान्, परन्तु स्वर्गः न भवति इत्युक्ते एतत् समीचीनं नास्ति इति पृच्छति। उदुम्बरवर्णानां घटीनां महत् मण्डलं, तत्र घटीनां वर्णः कः, उदुम्बरवर्णः। उदुम्बरम् इति कश्चन वृक्षविशेषः, ताम्रवर्णः इत्यर्थः। उदुम्बरवर्णानां घटीनां महत् मण्डलं पीतं, तत्सर्वमयं पीतवान्, न गमयेत् स्वर्गं। तत् सा सुरा तावत् मण्डलं न गमयति। किं तत् क्रतुगतं नयेत्, परन्तु सा एव घटी क्रतौ विद्यते, यागे विद्यते। तस्यां घट्यां तावत् तत्सदृशसुरा अस्ति, तत् पीत्वा अयं स्वर्गः गच्छति। कथम् एतत् इति पृच्छति। एवञ्च यदि तत्साधु यदि यागे विद्यमान घटे यदि पिबति तर्हि तद्यदि स्वर्गं गमयति तर्हि एतदपि स्वर्गं गमयेत्। एतत् स्वर्गं न गमयेत् इत्युक्ते यागे अपि स्वर्गं न गमयेत् इति वक्तव्यम् इति अस्य तात्पर्यम्। यदुदुम्बरवर्णानां घटीनां मण्डलं महति पीतं न गमयेत् स्वर्गं किं तत् कर्तुगतं नयेत् इति विद्यते। अयमपि श्लोकः प्रमाणं भवतु। यदि प्रमाणत्वेन स्वीकुर्मः तर्हि किं भवति, सुरापानं स्वर्गगमनं प्रति हेतुः भवेत् इति स्वीकर्तव्यं स्यात्। तत् स्वीकुर्मः किम् इति पृच्छति। तदानीं वदति भाष्यकारः, प्रमत्तगीषः एषः तत्र भवतः। अयमपि श्लोकः महर्षि कात्यायनेनैव प्रणीतः, परन्तु प्रमत्तगीतः, प्रमाद अवस्थायाम् उन्मत्त अवस्थायाम् एवं कश्चन श्लोकः लिखितः, सः प्रमाणं नास्ति। तर्हि यः श्लोकः तत्र उन्माद अवस्थायां प्रमाद अवस्थायां न गीतः स एव प्रमाणम्। यस्तु अप्रमत्तगीतः तत् प्रमाणं यस्तु प्रयुङ्क्ते। एवञ्च किम् अनेन किं ज्ञातम् इत्युक्ते, यस्तु प्रयुङ्क्ते कुशलो विशेषे
शब्दान् यथावत् व्यवहारकाले सोनन्तमाप्नोति जयं परत्र इत्युक्तत्वात् यः व्याकरणज्ञाता विद्यते तस्य किं भवति, तस्य जयः भवति, यतः व्याकरणम् अध्येयम् इति अनेन वाक्येन उच्यते। इतः परं तावत् अविद्वांसः प्रत्यभिवादे नाम्नो येन प्लुतिं विदुः कामं तेषु तु विप्रोष्य स्त्रीषु इव अयमहं वदेत्। इदानीं स्त्रीवन् मा भूम इत्यध्येयं व्याकरणम्। इदानीं प्रत्यभिवादनम् इति विद्यते। प्रत्यभिवादः प्रत्यभिवादनम् इति वदामः। कश्चन ब्राह्मण शिशुः ब्रह्मचारी नमस्करोति, नमस्कारानन्तरम् अभिवादये इति वदति। तत् श्रुत्वा वैयाकरणः ज्येष्ठः किं कुर्यात्, तस्य नाम गृहीत्वा तत् नाम तत्र प्लुतेन अयं वदेत्। इदानीं यदि तस्य तत्र विनायकः इति नाम, तर्हि आयुष्मान् एधि विनायक इति प्लुतस्वरः वक्तव्यः। आयुष्मान् भव विनायकशर्मन् इत्येवं रीत्या तेन यत् नाम अभिवादे उच्यते तत् नाम गृहीत्वा अयं यः वैयाकरणः सः तत् नाम प्लुतेन सह वदेत्। यदि प्लुतं न वदेत् अथवा प्लुतं वक्तव्यम् इति न जानाति, प्लुतः वक्तव्यः इति न जानाति, सः विद्वान् एव नास्ति, अपि तु अविद्वान्। ते सर्वेपि अविद्वांसः। अविद्वांसः के अविद्वांसः? ये प्रत्यभिवादे नाम्नः प्लुतिं नाम प्लुतः, नाम्नः प्लुतिं न विदुः, ह्रस्वः दीर्घः प्लुतः इति वदामः किल। तर्हि त्रिमात्रिकेण सः स्वरः वक्तव्यः। यदि न वदति तर्हि सः अविद्वान्। अविद्वांसः प्रत्यभिवादे नाम्नः येन प्लुतिं विदुः कामं तेषु तु विप्रोष्य। एवं बहिर्गत्वा आगच्छति, यदा बहिर्गत्वा आगच्छति तदानीं तान् दृष्ट्वा नमस्कुर्यात्, परन्तु अभिवादनं न कुर्यात्। अभिवादये इत्येवं रीत्या सः न वदेत्। केवलम् अहं गणपतिशर्मा, अहं विनायकः इत्येतावता उक्त्वा विरमेत् सः। अभिवादनस्य आवश्यकता नास्ति। किम् इत्युक्ते, कथम् एतत् जानाति? प्रत्यभिवादे नाम्नः प्लुतिः भवेत् इति कथं जानाति इत्युक्ते, व्याकरणं यः पठेत् स एव जानीयात्। प्रत्यभिवादे अशूद्रे इति विद्यते। एवञ्च प्रत्यभिवादनसमये प्लुतः प्रयोक्तव्यः इति वदति तत्सूत्रं। यदि तत्सूत्रं न पठति, अर्थात् व्याकरणं न पठति, तर्हि सः प्लुतं न विदति, न वेत्ति, तर्हि सः अविद्वान् स्यात्। यदि अविद्वान् स्यात् तर्हि तस्य विषये अभिवादनमेव न कर्तव्यं। वस्तुतः कस्य विषये अभिवादनं न कर्तव्यं? स्त्रीविषये, तत्र शूद्रविषये च अभिवादनं न कर्तव्यम्। एवञ्च अयं स्त्रीवत् स्यात्। यः प्रत्यभिवादे प्लुतं न वेत्ति सः स्त्रीवत् स्यात्। इत्युक्ते स्त्रीवत् यदि न स्यात् तर्हि व्याकरणाध्ययनं कर्तव्यम्। स्त्रीवत् मा भूम इति अध्येयं व्याकरणम्। एवञ्च व्याकरणाध्ययनस्य किं प्रयोजनम् इत्युक्ते, स्त्रीसादृश्यनिवृत्तिः एव, तदेव प्रयोजनं। स्त्रीवन् मा भूम इति अध्येयं व्याकरणम्। एतत् एकं प्रयोजनम्। अन्यत् विभक्तिं कुर्वन्ति। इदानीं याज्ञिकाः पठन्ति प्रयाजाः सविभक्तिकाः कार्याः इति, न चान्तरेण व्याकरणं प्रयाजाः सविभक्तिकाः शक्याः कर्तुं विभक्तिं कुर्वन्ति। एतावता समापयामः। श्रीगुरुभ्यो नमः।